सप्तचत्वारिंशः सर्गः तस्मिन् प्रविष्टे लङ्कायां कृतार्थे रावणात्मजे राघवं परिवार्याथररक्षोर्वाणरर्षभाः हनुमानङ्गदो नीलः सुषेनकुमोदो नलः गजो गवाक्षो गवयः शरभो गन्धमादनः जाम्बवाणृषभस्कन्धो रम्भशतबलिपृतुः योढाणिकाश्च यत्ताश्च द्रुमानादाय सर्वतः वीक्षमानादिशः सर्वास्तिर्यघूर्ध्वं च वानराः तृणेष्वपि च चेष्टस्तु रक्षसायिते मेनिरे रावणश्चापि संहृष्टो विसृज्येन्द्रजितं सुतम् रक्षणी रक्षसीस्तदा राक्षस्यस्त्रे जटाजाचापि राक्षस्य त्रिझटा चापि शासनात् तमुपस्थिताः ता उवाच ततो हृष्टो रक्षसी रक्षसाधिपः हताविन्दजिताख्यात वैदेह्यरामलक्ष्मणौ पुष्पकं तत्समारोप्य दर्शयध्वं रणे हतौ यदाश्रयादवष्टब्धा मामु मामुपतिष्ठते सोऽस्या भर्ता सह भ्रात्रा नियतोरणमूर्ध्नी निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली मामुपस्तास्यते ते सीता सर्वाभरणभूषिता अद्य प्राप्तं रणे रामं सलक्ष्मणम् अवेक्ष्य विने वृत्ता सा चान्यां गते अनपेक्षा विशालाक्षे मामुपस्थास्यते स्वयं तस्य तद्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्त तास्ततेत्युक्त्वा जग्मुर्वै यत्र पुष्पकं ततः पुष्पकमादाय राक्षस्य रावणाज्ञया कास्तां ताम् मैथिलीम् समुपाणयन् तामादाय तु रक्षस्य भर्तृशोकपराजिताम् सीतामारोपयामासोर्विमानं पुष्पकं तदा ततः पुष्पकमारोप्य सीतां त्रिजटया सह जग्मुर्दर्शयितुं तस्यै राक्षस्य रामलक्ष्मणो रावणश्चारयामास पताका ध्वजमालिनीम् प्राघोषयतहृष्टश्च लङ्कायां राक्षसेश्वरः राघवो लक्ष्मणश्चैव हताविन्द्रजितारणे विमानेनापि गत्वा तु सेतात्रिझटया सह ददर्शवानराणां तु सर्वं सैन्यं निपातितम् प्रहृष् दुष्टमनसापी दधर्श पिशीताशना वनरांशातिदुखातामलक्ष्मण पार्श्वत तत सेदर्शो भोशयानो शरतलगौ लक्ष्मण चम च विसंयो शरपीड़ विध्वस्त कवचौ कवचौवीरौ सायकैश्चिन्न सर्वाङ्गौ शरस्तम्भमयोक्षितौ तौ दृष्ट्वा भ्रातरौ तत्र प्रवीरौ पुरुषर्षभौ शयानौ पुण्डरीकाक्षौ कुमाराविव पावकी शरतल्पगतौ वीरो तथा भूतौ नर्षभौ दुःखार्तकरुणं सीता सुभृशं विललापः भर्ता रमणवद्याङ्गे लक्ष्मणम् चासि तिक्षणा प्रेक्षपां शुषुच्चिष्टन्तौ रुरोदजनकात्मजा सबाष्पशोका बिहता समीक्ष्य तौ भ्रातरो देव सुत प्रभावो वितर्कयन्ते निधनं तयोसा दुःखान् विता वाक्यमिदं जगाद इत्याश श्रीमद् वाल्मीकि आदिकાવ्ये युद्धकाण्डे सप्तचत्वारिंशह सर्गा